नूतन वैद्यशाला उस्मानिया वैद्यशाला निर्माण समये यथाशक्ति भूमि पूजा शंकुस्थापन कर्मणि कर्तुं मम अधिकार योग्यता सिद्धिरस्तु भवन्तो ब्रुवन्तु कर्तुं तव अधिकार योग्यता सिद्धिरस्तु। हरिः ओम भूमिर्भौम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्ते देव्यतिरग्निमन्नादमन्नाद्यायाद कलेन्द्रा शांति शांति। ओम शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारो। ओम शांति शांति शांति। भूमिर्भूम కూర్చో కింద కూర్చో భూమిర్భూం వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం ధ్రువేణ అవిషా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం। ओम ओषधय सम्मदन्ते सोमेन सा राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि। ओम ध्रुवं ध्रुवेण अभिषा तस्मै देवा अधिब्रुवन् अयं च ब्रह्मणस्पतिः। गातुं यज्ञाय गातुं यज्ञपते दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं गातु भेषजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ओम शांति शांति शांति। स्वामी पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं वृतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा।